सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। हेन्री ला ग्वार्डीवर्यः जनसेवायां विशेषतः आसक्तः। सः न्यूयार्क् नगरस्य प्रमुखः सन् तस्य नगरस्य सर्वाङ्गीणाम् उन्नतिं साधितवान्। सः कदाचित् न्यायाधीशत्वेन यदा कार्यं करोति स्म तदा प्रवृत्ता घटना एषा। काचित् वृद्धा पौण्ड्मितस्य ब्रेड् खाद्यस्य चौर्यं यत् कृतवती तन्निमित्तीकृत्य न्यायालयं प्रति आनीता आसीत्। अपराधिस्थानस्था सा भीत्या कम्पते स्म। विचारणा आरब्धा। स्वस्य चौर्यम् अङ्गीकुर्वती सा वृद्धा अवदत्, अहमस्मि निर्गतिका, विधवा पुत्री, उभौ दौहित्रौ च मया सह निवसतः। पुत्री अनारोग्यात् शयितवती अस्ति गृहे। दौहित्रौ बुभुक्षाकारणतः रोदनं कुरुतः। अतः अहम् अनन्यगतिकतया आपणात् पौण्ड्मितं ब्रेड् खाद्यं चोरितवती। दारिद्र्यस्य असहायकतायाः च कारणतः मया अपराधः कृतः, कृपया क्षन्तव्या अहम् इति। किन्तु ब्रेड् खाद्यापणिकः अवदत्, चौर्यम् अपराधाय एव। चौर्यं कृतवत्यै क्षमा दीयते चेत् तत् दुष्टपरम्परायाः नान्द्यै भवेत्। अतः एतस्यै दण्डः देयः एव इति। उभयपक्षीयमपि वादं श्रुत्वा न्यायाधीशः निर्णयं श्रावितवान्। चौर्यं यत्कृतं तदर्थं $10 मितः दण्डः वृद्धया देयः इति। मम समीपे $1 मितं वा धनं यदि स्यात् तर्हि अहं चौर्यं किमर्थं कुर्याम्? मदीया या दुरवस्था अस्ति तस्याः उत्तरदायी अस्ति अयं समाजः एव इति अवदत् वृद्धा। तदा न्यायाधीशः दण्डधनं स्वयं दत्त्वा उदरपोषणाय एतया वृद्धया अनन्यगतिकतया चौर्यं कृतम्। एषा स्थितिः नितरां लज्जास्पदम्। अत्र अस्माकं सर्वेषामपि उत्तरदायित्वम् अस्ति इति उक्त्वा अत्र उपस्थितः सर्वः अपि $अर्ध मितं धनं दद्यात् दण्डत्वेन इति आज्ञाम् अकरोत्। स्वभागत्वेन $अर्ध मितं धनं दत्तं तेन। ब्रेड् खाद्यापणिकम् अविहाय सर्वैः अपि $अर्ध मितं धनं दत्तम्। एतेन क्रमेण $50 निमित्तं धनं सङ्गृहीतम् अभवत् तत्र। तावत् धनं वृद्धायै दत्तवान् न्यायाधीशः। विषादेन न्यायालयम् आगता वृद्धा विकसितवदना सती न्यायाधीशं कृतज्ञतया नमस्कृत्य ततः निर्गता।